अर्जुना उवाच एवं सततयुक्ता ये भक्ताः त्वं पर्युपासते एषाद्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेश्य मनो ये मम नित्ययुक्ता उपासते श्रद्धया पर्योपेताः ते मे युक्ततमा मताः। एत्वक्षरमनिर्देश्यम् अव्यक्तं परिभासते सर्वत्र गमचिन्त्यं च कूटस्थमचलध्रुवं संयमेन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवक्तिरवाप्यते। एतु सर्वाणि कर्माणि मयि सन्न्यस्यमत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धार्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसं मय्येव मनः दत्स्व मयि बुद्धिं निवेशय निवशिष्यसि मय्येव अत ऊर्ध्वं न संशयः अत चित्तं समादातुं न शक्नोषि मयि स्थिरम्। अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अभ्यासेऽभ्यासमग्रोऽसि मत्कर्म परमो भव वदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अदैतदप्यशक्तोषि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागः तदकुरु यथात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानाद् विशिष्यते ध्यानात् कर्मफलत्यागः त्यागात् शान्तिरनन्तरम् अद्वेषः सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहंकारः समदुःखः शमी सततं योगी यथात्मदृढनिश्चयः मयार्पितमनोबुद्धिः यो मद्भक्तमे प्रियो नरः। यस्मान्नो द्विधते लोको लोकान्नो द्विधते क्षयः मत्स्यमत्स्यद्वयोद्वैगैः मुक्तो यश च मे प्रियः अनपेक्षा सुचिद्दक्षा उदासीनुगतव्यः सर्वारंभ परित्यागी यो मद्भक्त मे प्रियो नरः। यो न हृष्यति न द्वेष्टि न शोचति न कांक्षति शुभाशुभ परित्यागी भक्तिमान् मे प्रियो नरः। च मित्रे च तथा मानावमानयोः शीतोष्णसुखदुःखेषु समसंगविवर्जितः तुल्यनिन्दास्तुतिर्मौनी यो मद्भक्त मे प्रियो नरः।